सर्वेभ्यो नमो नमः। आज मैं लघु सिद्धांत कौमुदी का संपूर्ण समास सुनाने जा रहा हूँ। श्री गणेशाय नमः। अथ समासाः। तत्रादौ केवल समासः। समासः पंचधा। तत्र समसनं समासः स च विशेष संज्ञा विनिर्मुक्तः केवल समासः प्रथमा। प्रायेण पूर्व पदार्थ प्रधानो व्यय भावो द्वितीयः। प्रायेणोत्तर पदार्थ प्रधानस्तत्पुरुषस्तृतीयः। तत्पुरुष भेदः कर्मधारयः। कर्मधारय भेदो द्विगुः। प्रायेणान्य पदार्थ प्रधानो बहुव्रीहि चतुर्थः। प्रायेणोभय पदार्थ प्रधानो द्वन्द्वः पंचमः। समर्थः पद विधि। पद संबंधी यो विधि स समर्थाश्रितो बोध्यः। प्राक् कडारात् समासः। कडाराः कर्मधारय इत्यतः प्राक् समास इत्यदि क्रियते। सः सुपा सुप्सुपा सह वा समस्यते। समासत्वात् प्रातिपदिकत्वेन सुपो लुक्। परार्थाभिधानं वृत्तिः स परार्थाभिधानं वृत्तिः। कृत्तद्धि समासैकशेषणाद्यन्त धातुरूपाः पञ्चवृत्तयः। वृत्त्यर्थावबोधकं वाक्यं विग्रहः। स च लौकिको लौकिकश्चेति द्विधा। तत्र पूर्वं भूत् इति लौकिकः पूर्वं भूत्सु इत्यलौकिकः। भूतपूर्वः भूतपूर्वे चरडिति निर्देशात् पूर्वनिपातः। इवेन समासो विभक्तिलोपश्च वागर्थो इव वागर्थाविव इति केवल समासः। अथाव्ययीभावः। अव्ययीभावः अधिकारोऽयं प्राक् तत्पुरुषात्। अव्ययं विभक्ति समीप समृद्धि वृद्ध्यर्थाभावात्यया संप्रति शब्द प्रादुर्भाव पश्चाद्यथानुपूर्व योग पद्य सादृश्य संपत्ति साकल्यांत वचनेषु विभक्त्यर्थादिषु वर्तमानमव्ययं सुबन्तेन सह नित्यं समस्यते सोऽव्ययीभावः। प्रायेणा विग्रहो नित्यसमासः। प्रायेणा स्वपद विग्रहो वा। विभक्तौ हरिगि अधि इति स्थिते प्रथमानिर्दिष्टं समास उपसर्जनं। समासशास्त्रे प्रथमानिर्दिष्टम् उपसर्जन संज्ञं स्यात्। उपसर्जनं पूर्वं समासे उपसर्जनं प्राक् प्रयोज्यम् इत्यधेः प्राक् प्रयोगः। सुपो लुक् एकदेश विकृतस्य नन्यत्वात् प्रातिपदिक संज्ञायां स्वादुत्पत्तिः। अव्ययीभावश्चेत्यव्ययत्वात् सुपो लुक् अधिहरि अव्ययीभावश्च अयं नपुंसकं स्यात्। नाव्ययीभावादितों तु पंचम्या अदन्तादव्ययीभावात् सुपो न लुक् तस्य पंचमीं विना अमादेशश्च स्यात्। गाः पातीति गोपास्तस्मिन् नित्यधि गोपाम्। तृतीया सप्तम्योर्बहुलं मदन्तादव्ययीभावात् तृतीया सप्तम्योर्बहुलम् अं भावः स्यात्। अधिकोपम् अधिकोपेन अधिकोपे वा। कृष्णस्य समीपम् उपकृष्णं। मद्राणां समिद्धि सुमद्रं। यवनानां वृद्धिर्यवनम्। मक्षिकाणामभावो निर्मक्षिका। हिमस्यात्ययोति हिमं। निद्रा सम्प्रति न युज्यत इत्येतत् निद्राम्। निद्रा सम्प्रति न युज्यत इत्येतत् निद्राम्। हरिशब्दस्य प्रकाश इति हरि। हरिशब्दस्य प्रकाश इति हरि। विष्णोः पश्चादनुविष्णु। योग्यता वीप्सा पदार्थाः निवृत्तिसादृश्यान्यथार्थाः। रूपस्य योग्यम् अनुरूपम् अर्थम् अर्थं प्रति प्रत्यर्थं शक्तिम् अनतिक्रम्य यथाशक्ति। अव्ययीभावे च काले सह स्यादव्ययीभावे न तु काले। हरेः सादृश्यं स हरि। सदृशः सख्यः स सखी। ज्येष्ठस्यानुपूर्वे हरेः सादृश्यं स हरि। ज्येष्ठस्यानुपूर्वे णेत्यनुज्येष्ठं। चक्रेण युगपत् स चक्रं। सदृशः सख्यः स सखी। छत्राणां सम्पत्तिः स छत्रं। तृणमप्य परित्यज्य सतृणमति। अग्निग्रन्थपर्यन्तमधीते साग्नि। नदीभिः सह संख्या समस्यते। समाहारे चायं विशते। द्वियमुनं पंचगंगं। तद्धिताः आपञ्चम समाप्तेरधिकारोऽयम्। अव्ययीभावे शरत् प्रभृतिभ्यः शरदादिभ्यश्च समासान्तो व्ययीभावे शरदः समीपम् उपसरदं प्रतिविवासं। जराय जरश्च उपजरसम् इत्यादि। अनश्च अनन्तद्व्ययीभावात् टच् स्यात्। नस्तद्धिते नान्तस्य भस्य टेर् लोपस्तद्धिते उपराजम् उपजरसम्। नपुंसकादन्यतरस्याम्। अनन्तं यत् क्लीबं तदन्तादव्ययीभावात् टज्वा स्यात्। उपचर्वम् उपचर्म। झया झयन्तादव्ययीभावात् टज्वा स्यात्। उपसमिधम् उपसमित् इत्यव्ययीभावः। अथ तत्पुरुषः अधिकारोऽयं प्राक् बहुव्रीहेः। द्विगुश्च द्विगुरपि तत्पुरुषसंज्ञकः स्यात्।
द्वितीया श्रितातीर पतिर्गतात्यस्थ प्राप्तापन्ने द्वितीयांतं श्रिताति प्रकृतिकैः सुबन्तैः सह वः समस्ते स च तत्पुरुषः कृष्णं श्रितः कृष्णश्रित इत्यादि। तृतीया तत्कृतार्थेन गुणवचनेन तृतीयांतं तृतीयांतार्थ कृत गुणवचनेनार्थेन च सह वा प्राग्व संकुलया खंडः संकुला खंडः धान्येनाथो धान्यार्थः तत्कृतेतिकम् अक्षराकाढः। कर्तृकरणे कृता बहुलम कर्तृकरणे च तृतीय कृतन्तेन बहुलम प्राग्वत्। हरिणात्रातो हरित्राता नखैः भिन्न नखभिन्नः कृत ग्रहणे गतिकारक पूर्वस्यापि ग्रहणं नखनिर्भिन्नः। चतुर्थी तदर्थार्थ बलिहित सुख रक्षितैः। चतुर्थंतार्थाय तद्वाचिना अर्थादिभिश्च चतुर्थंतं वा प्राग्वत्। यूपाय दारु यूप दारु तदर्थेन प्रकृति विकृति भाव एवेष्टः। रंधनाय थाली अर्थेन नित्य समासो विशेषलिंगिता चेति वक्तव्यम्। यूपाय दारु यूप दारु द्विजा यूपाय दारु अर्थेन नित्य समासो विशेषलिंगिता चेति वक्तव्यं। द्विजार्थः सूपः द्विजार्थः यवागो द्विजार्थं पयः भूतवली गोहितं गोसुखं गोरक्षितम्। पंचमी भयं चोरात् भयं चोरभयं स्तोकान्तिक दूरात् कृच्छ्राडिक्तेन। पंचम्याः स्तोकादिभ्यः अलुगुत्तरपदे स्तोकान् मुक्तः अन्तिकादागतः अभ्यासादागतः दूरादागतः कृच्छ्रादागतः। षष्ठी सुबन्तेन प्राग्वत् राजपुरुषः षष्ठी सुबन्तेन प्राग्वत् राजपुरुषः। पूर्वापरधरोत्तरमेकदेशनैकाधिकरणे अवयविना सह पूर्वादयः समस्यन्ते एकत्व संख्या विशिष्टश्चेदवयवि षष्ठी समासापवादः। पूर्वं कायस्य पूर्वकायः अपरकायः पूर्वं कायस्य पूर्वकायः अपरकायः एकाधिकरणे किं पूर्वच्छात्राणाम्। अर्धं नपुंसकं समासवाच्यशब्दनित्यं क्लीबे स प्राग्वत्। अर्धं विपल्याः अर्धविपली। सप्तमी सौंडे सप्तम्यन्तं सौंडादिभिः प्राग्वत्। अक्षेर सौंडः अक्षसौंड इत्यादि। द्वितीय तृतीयेत्यादि योग विभागादन्यत्रापि तृतीयादि विभक्तीनां प्रयोगवशात् समासो ज्ञेयः। दिक्संख्ये संज्ञायां संज्ञायामेवेद नियमार्थं सूत्रं पूर्वेषु कामशमे सप्तर्षयः तेनेन उत्तराविच्छाः पंच ब्राह्मणाः। तद्धितार्थोत्तरपदसमाहारे च तद्धितार्थे विषये उत्तरपदे च परतः तद्धितार्थे विषये उत्तरपदे च परतः समाहारे च वाच्ये दिक्संख्ये प्राग्वत्। पूर्वस्यां शालायां भवा पूर्वाशाला इति समासे जाते सर्वनाम्नो वृत्तिमात्रे पुंमद्भावः। सर्वनाम्नो वृत्तिमात्रे पुंमद्भावः। दिक्पूर्वपदाद संज्ञायां यः अस्मात् भवाद्यर्थे यः स्यात् संज्ञायां तद्धितेषु चामादे यतिरिति च तद्धितेषु चामादे रचो वृद्धिः स्यात्। यस्येति च पौर्वशालः पंचकावोधनं यस्येति त्रिपदे बहुव्रीहो द्वन्द्व तत्पुरुषयोरुत्तरपदे नित्यसमासवचनम्। गोर तद्धितुलुकि गोन्ता तत्पुरुषा टच्छ्या समासान्तो न तु तद्धितुलुकि पंचगवधनः। तत्पुरुषः समानाधिकरणः कर्मधारयः। संख्या पूर्व द्विगु तद्धितार्थे तत्रोक्तस्त्रिविधा संख्या पूर्व द्विगु संज्ञा स्यात्। द्विगुरेक वचनं द्विगुर्थः समाहार एक वत्स्यात् सा नपुंसकं समाहारे द्विगुर्द्वन्द्वश्च नपुंसकं स्यात्। पंचानां गवां समाहारः पंचगवम्। पंचानां गवां समाहारः पंचगवम्। विशेषणं विशेष्येण बहुलं भेदकं भेद्येन समानाधिकरणेन बहुलं प्राग्वत्। नीलमुत्पलं नीलोत्पलं बहुलग्रहणात् क्वचिन् नित्यं कृष्णसर्पः क्वचिन्न रामो यमदग्न्यः क्वचिन्न रामो यमदग्न्यः। उपमानानि सामान्यवचनैः। घन इव श्यामो घनश्यामः शाकपार्थिवादीनां सिद्धये उत्तरपदलोपस्योपसंख्यानं। शाकप्रियः पार्थिवः शाकपार्थिवः देवपूजको ब्राह्मणो देवब्राह्मणः। नै नै सुपाः सह समस्यते। न लोपो नयः नयो न श्लोक उत्तरपदे न ब्राह्मणः अब्राह्मणः। तस्मान्नुडति लुप्तनकारान्ये उत्तरपदस्य अजादिर्नुडागमः स्यात्। अनश्वः नैकधेत्यादौ न शब्देन सह सुप्सुपेत् समासः कुक्वते प्रादयः। एते समर्थे नित्यं समस्यन्ते कुत्सितः पुरुषः कुपुरुषः। ऊर्यादिच्युडाचश्च ऊर्यादयश्चन्ताडाचन्ताश्च क्रियायोगे गतिसंज्ञाः स्युः। उरीकृत्य शुक्लीकृत्य पटपटाकृत्य प्रादेवताद्यर्थे प्रथमया। प्रगत आचार्यः प्राचार्यः इत्यादयः क्रान्ताद्यर्थे द्वितीयया। अतिक्रान्तो मालामति विग्रहे एक विभक्ति च पूर्व निपाते। विग्रहे यन्नियत विभक्तिकं तदुपसर्जनसंज्ञं स्यात् तस्य पूर्व निपातः। गोस्त्रियोरुपसर्जनस्य उपसर्जनं यो गो शब्दः गोस्त्रियोरुपसर्जनस्य उपसर्जनं यो गो शब्दः
उपसर्जनम योगो शब्दः स्त्री प्रत्ययान्तं च तदन्तस्य प्रातिपदिकस्य ह्रस्वः स्यात् अतिमालः अवादयः कुष्ठाद्यर्थे तृतीयया अवकुष्ठः कोकिलया अवकोकिलः पर्यादयो ग्लानाद्यर्थे चतुर्थ्या परिग्लानोऽध्ययनाय पर्यध्ययनः निरादयः क्रान्ताद्यर्थे पंचम्या निष्क्रान्तः कौशाम्ब्याः निष्कौशाम्बी तत्रोपपदं सप्तमीस्थं कर्मणि सप्तम्यन्ते पदे कर्मणि इत्यादौ वाच्यत्वेन निष्ठं यत् कुम्भादि तद्वाचकं पदम उपसंज्ञं स्यात् उपपदमतिं उपपदं सुबन्तं समर्थे नित्यं समस्यते अतिङन्तश्चायन समासः पूर्वेषु काम अतिङन्तश्चायन समासः कुम्भं करोति इति कुम्भकारः अतिं किम्मा भवान् भूत वांग इलुंगी सप्तमी निर्देशान मांगु पदम गतिकारकोपदानां कृतभिः सह समासवचनं प्राक्तभुत्पत्तेः व्याघ्री अश्वकृति कच्छपीत्यादि तत्पुरुषस्याङ्गुले संख्याव्यादेरङ्गुल्यन्त्यस्य समासान्तो स्यात् द्वे अङ्गुली प्रमाणमथ द्व्यङ्गुलं निरगतम् अङ्गुलिभ्यो निरङ्गुलम् अहः सर्वैकतेन संख्यात् पुण्याच्च रात्रेः एभ्यो रात्रेरस्य संख्याव्यादेः अहर्ग्रहणं द्वन्द्वार्थं रात्रान्नाः पुंसि एतदन्तद्वन्द्व तत्पुरुषः पुंसेव अहश्च रात्रश्चाहो रात्रः सर्वरात्रः संख्यात रात्रः संख्या पूर्वं रात्रं क्लीबं द्विरात्रं त्रिरात्रं राजाः सखिभ्यश्च एतदन्तात् तत्पुरुषः टच्च समासान्तो एतदन्तात् तत्पुरुषः टच् स्यात् परम राजः आन महतः समानाधिकरण जातीयो महदाकारोता देशः समानाधिकरणे जातीये उत्तरपदे च परतः महाराजः महाराजः महाप्रकारो जातीयर प्रकारवचने जातीयर महाप्रकारो महाराजः द्वष्टनः संख्यायां बहुव्रीः सीत्योः आस्याद्दौ च दश्च द्वादश अष्टाविंशतिः त्रेस्त्रयः त्रयोदश त्रयोविंशतिः त्रयस्त्रिंशत् परवल्लिङ्गं नित्यसमासवचनं परवल्लिङ्गं द्वन्द्व तत्पुरुषयोः एतयोः परपदस्यैव लिङ्गं सत् कुक्कुट मयूर्याविमे मयूरी कुक्कुटाविमौ अर्थ विपरीत द्विगु प्राप्तापन्ना लंपूर्वकृति समासे प्रसेदो वाच्य पंचसु कपालेषु संस्कृत पंचकपालः पुरोडासः प्राप्तापन्ने च द्वितीयया समसेते कारश्चानयोरन्तादेशः स्यात् प्राप्तो जीविकां प्राप्तजीविका आपन्नजीविका अलङ्कुमारी अलङ्कुमारी अतएव ज्ञापका समासः निष्कौशाम्बी अर्धर्चाः पुंसिचा अर्धर्चादयः शब्दः अर्धर्चाः पुंसिचा अर्धर्चादयः शब्दः पुंस क्लीबे जसु अर्धर्चा अर्धर्चम एवं ध्वज तीर्थ शरीर मंडप यूप देहांकुश पात्र सूत्रादयः सामान्य नपुंसकं मृदु पचति प्रातः कमनीयम् इति तत्पुरुषः अथ बहुव्रीहिः शेषो बहुव्रीहि अधिकारोऽयं प्राग्द्वन्द्वात् अनेकमन्यपदार्थे अनेकं प्रथमान्तमन्यस्य पदस्यार्थे वर्तमानं वा स्यात् स बहुव्रीहिः सप्तमी विशेषणे बहुव्रीहो सप्तम्यन्तं विशेषणं सप्तमी विशेषणे बहुव्रीहो सप्तम्यन्तं विशेषणं च बहुव्रीहो पूर्वं स्यात् अतएव ज्ञापकादिव्यधिकरणपदो बहुव्रीहि हलदन्तात् सप्तम्याः संज्ञायां हलन्ताद्दन्ताच्च सप्तम्या अलोक कंठे कालः प्राप्तमुदकं यंसा प्राप्तोदको ग्रामः ऊढरथो नदवान् उपहृत पशुरुद्रः उद्धृतौदना स्थाली पीताम्बरो हरि वीर पुरुषको ग्रामः प्रादिभ्यो धातुजस वाच्यो वाच्योत्तरपदलोपः प्रपततर्पणः प्रपरणः नयोस्तर्थानां वाच्यो वाच्योत्तरपदलोपः अविद्यमान पुत्रः अपुत्रः स्त्रियाः पुंमदभाषित पुंसकादनुंग स्त्री समानाधिकरणे स्त्रियां पूर्णे प्रियादिषु उक्त पुंसकादनुंग उंगो भावो श्यामिति बहुव्रीहि निपातनात् पंचम्यालोक षष्ठ्याश्लोक तुल्य प्रवृत्ति निमित्ते दुक्त पुंसकं तस्मात् पर उंगो भावो यत्र तथा भूतस्य स्त्रीवाचक शब्दस्य पुंवाचकस्य रूपं स्यात् समानाधिकरणे स्त्रीलिंगे उत्तरपदे न तु पूर्णायां प्रियादौ च परतः गो स्त्रियोरिति ह्रस्वः चित्रगो रूपवद भार्या अनुंकी वामोरु भार्या वामोरु भार्या पूर्णायां तु अपूर्णे प्रमाण्यो पूर्णार्थ प्रत्ययान्तं यत् स्त्रीलिंगं तदन्तात् प्रमाण्यन्ताच्च बहुव्रीहिरप् स्यात् कल्याणी पंचमी यासां रात्रिणां ताः कल्याणी पंचमा रात्र्यः स्त्री प्रमाणी स स्त्री प्रमाणः अप्रियादिषु किं कल्याणी प्रिय इत्यादि बहुव्रीह्यो सख्यक्षिणो स्वाङ्गात् सत् बहुव्रीह्यो सख्यक्षिणो स्वाङ्गात् सत् स्वाङ्वाच सख्यक्षन्तात् बहुव्रीहे षट् स्यात् दीर्घ सख्ता जलजाक्षी स्वांगात् किं दीर्घ शक्ति सकटं स्थूलाक्षा वेणु यष्टि अक्षरो दर्शनादिति वक्ष्यमाणो द्वित्रिभ्यां स मूर्धनाभ्यां मूर्धना स सद्बहुव्रीहो द्विमूर्धा त्रिमूर्धा अंतर्बहिर्भ्यां च लोम्नः
आभ्याम लोमनोप स्यात् बहुव्रीहो अंतर्लोमः बहिर्लोमः पादस्य लोपो हस्त्यादिभ्यः पादस्य लोपो हस्त्यादिभ्यः हस्त्यादिवर्जितादुपमानात् परस्य पादशब्दस्य लोपः स्यात् बहुव्रीहौ व्याघ्रस्य पादावस्य व्याघ्रपात् अहस्त्यादिभ्यः किं हस्तिपादः कुसूलपादः संख्यासु पूर्वपादस्य लोपः स्यात् बहुव्रीहौ द्विपासु पादुद्भ्यां काकुदस्य लोपः स्यात् उत्काकुद विकाकुद पूर्णादिभाषा पूर्णकाकुदः पूर्णकाकुद सुहृद दुर्हृदौ मित्रामित्रयोः सुदुर्भ्यां हृदय हृद्भावो निपात्यते सुहृन् मित्रं दुर्हृन् मित्रः पुरः प्रभृतिभ्यः कप सोपदादौ पाशकल्पकामेषु परेषु पाशकल्पकामेषु सर्गस्य सः कस्कादिषु च एष्विड् उत्तरस्य विसर्गस्य शून्यस्य तुषा इति सः व्यूढो रस्का इडः स इड उत्तरस्य विसर्गस्य सः पाशकल्पकामेषु परेषु प्रियसर्पिषका निष्ठानिष्ठान्तं बहुव्रीहो पूर्वं स्यात् युक्तयोगः शेषाद्विभाषा अनुक्तसमासान्तात् बहुव्रीहे कब्वा महायशस्कः महायशा इति बहुव्रीः। अथ द्वन्द्वः चार्थे द्वन्द्वः अनेकं सुबन्तं चार्थे वर्तमानं वा समासते सा द्वन्द्वः समुच्चयान् वाचयेतरेतरयोः समाहाराश्चार्थ तत्र ईश्वरं गुरुं च भजस्व इति परस्पर निरपेक्षस्यानेकस्यैकस्मिन्नन्वये समुच्चयः भिक्षामड्गां चान इत्यन्यतरस्यानुषङ्गिकत्वे सौनान्वयोन्वाच्यः अनियोरसामर्थ्यात् समासो न धव खदिरो छिन्दी इति मिलितानाम् अन्वयतरयोगः संज्ञापरिभाषामिति समूहः समाहारः राजदन्तादिषु परम् एषु पूर्वप्रयोगार्हं परं स्यात् दन्तानां राजानो राजदन्ता धर्मादिषु नियमार्थधर्मो धर्मार्थावित्यादि द्वन्द्वे घी संज्ञं पूर्वं स्यात् हरिश्च हरश्च हरिहरौ अजाद्यन्तं द्वन्द्वे पूर्वं स्यात् ईश कृष्णौ अल्पाचतरं शिव केशवौ पिता मात्रा सह उक्तो पिता वा शिष्यते माता च पिता च पितरौ माता पितरौ वा द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् येषां द्वन्द्व एकत्पाणिपादं मार्दङ्गिकवैणविकं रथिकाश्वारोहं द्वन्द्वाच्युतसहान्तात् समाहारे च वर्गान्तादसहान्ताच्च द्वन्द्वाट्च समाहारे वाक् च त्वक् वाक्त्वचं त्वक्सजं समीदृशतं वाक्त्वचं छत्रोपानहं समाहारे किं प्राविट्शरदम् इति द्वन्द्वः। अथ समासान्ता हरिपूरब्धूपथामानक्षे आनक्षेति छेदः अर्गाद्यन्तसमासस्य अप्रत्ययोन्ता विवक्षे या धूस्तदन्तस्य तुना अर्धर्चः विष्णुपुरं विमलापं सरा राजधुरा अक्षेतु अक्षधू दृढधू रक्षा सखिपथात्रमिपथो देशः अक्षरो दर्शनात् अक्षुपर्यायात् अक्षरोश्च समासान्तः गवामक्ष्यो गवाक्षा उत्सर्गाद्दध्वनः प्रकृतोध्वानं प्राद्धो रथान्न पूजनात् पूजनार्थात् परेभ्यः समासान्तः न सुराजा अतिराजा इति समासान्ताः। यदि आज के कंठस्थ पाठ में कोई भी त्रुटि हो तो कृपया कमेंट बॉक्स में कमेंट करें। राधे राधे।